अथाष्टषष्टितमः सर्गः। तेषाम् तद्वचनम् श्रुत्वा वसिष्ठः प्रत्युवाचः मित्रामात्यजनान् सर्वान् ब्राह्मणांस्तानिदम् वचः यदसौ मातुलकुले दत्तराज्यः परम् सुखी भरतो वसति भ्रात्रा शत्रुघ्नेन मुदान्वितः तच्छीघ्रम् जवनादूता गच्छन्तु त्वरितम् हयैः आनेतुम् भ्रातरौ वीरौ किम् समीक्षामहे वयम् गच्छन्त्विति ततः सर्वे वसिष्ठम् वाक्यमब्रुवन् तेषाम् तद्वचनम् श्रुत्वा वसिष्ठो वाक्यमब्रवीत् एहि सिद्धार्थविजय जयन्ताशोकनन्दन श्रूयतामिति कर्तव्यम् सर्वानेव ब्रवीमिवः पुरम् राजगृहम् गत्वा शीघ्रजवैर्हयैः त्यक्तशोकैरिदम् वाच्यः शासनाद्भरतो मम पुरोहितस्त्वाम् कुशलम् प्राह सर्वे च मन्त्रिणः त्वरमाणश्च निर्याहि कृत्यमात्यैकम् त्वया मा चास्मै प्रोषितम् रामम् मा चास्मै पितरम् वृतम् भवन्तः शंसिषुर्गत्वा राघवाणामितः क्षयम् कौशेयानि च वस्त्राणि भूषणानि वराणि च क्षिप्रमादाय राज्ञश्च भरतस्य च गच्छत तत्तपथ्यशनादूता जग्मुः स्वम् निवेशनम् केकयांस्ते गमिष्यन्तो हयानारुह्य सम्मतान् ततः प्रास्थानिकम् कृत्वा कार्यशेषमनन्तरम् वसिष्ठेनाभ्यनुज्ञाता दूताः सन्त्वरितम् ययुः न्यन्तेनापरतालस्य प्रलम्बस्योत्तरम् प्रति निषेवमाणास्ते जग्मुर्नदीम् मध्येन मालिनीम् तेहास्तिनपुरे गङ्गाम् तीर्त्वा प्रत्यङ्मुखाययुः पाञ्चालदेशमासाद्य मध्येन कुरुजाङ्गलम् सरांसि च सुफुल्लानि नदीश्च विमलोदकाः निरीक्षमाणा जग्मुस्ते दूताः कार्यवशाद्रुतम् ते प्रसन्नोदकाम् दिव्याम् नानाविहगसेविताम् उपाति जग्मुर्वेगेन शरदण्डाम् जलाकुलाम् निकोलवृक्षमासाद्य दिव्यम् सत्योपयाचनम् अभिगम्याभिवाद्यन्तम् कुलिङ्गाम् प्राविशन् पुरीम् अभिकालम् ततः प्राप्य तेजोऽभिभवनाच्युताः पितृपैतामहीम् पुण्याम् तेरुरिक्षुमतीम् नदीम् अवेक्ष्याञ्जलिपानांश्च ब्राह्मणान् वेदपारगान् ययुर्मध्येन बाल्हीकान् सुदामानम् च पर्वतम् विष्णोः पदम् प्रेक्ष्यमाणा विपाशाम् चापि शाल्मलीम् नदीर्वापी तडाकानि पल्वलानि सरांसि च पश्यन्तो विविधांश्चापि सिंहान् व्याघ्रान् मृगान् द्विपान् ययोः पथाति महता शासनम् भर्तुरीप्सवः ते श्रान्तवाहनादूता विकृष्टेन सतापथा गिरिव्रजम् पुरवरम् शीघ्रमासे दुरञ्जसा भर्तः प्रियार्थम् कुलरक्षणार्थम् भर्तुश्च वंशस्य परिग्रहार्थम् अहेडमानास्त्वरया स्म दूता रात्र्यान्तु ते तत्पुरमेव याताः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 68तमः सर्गः।